भूतभव्यो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञक्षेत्रपालश्च क्षेत्रदर्शक्रियो विराट् संसारवासी मांसासी हर्पराशि स्मराङ्कृत रक्तप्रमाणवर्षिद्ध सिद्धिदर्शिद्धसेवित कंकालरावशमन पराकाष्ठातनुकवि प्रियेतो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कंकाली धूम्रलोचनः अभिरुर्वेरवीनाथो भूतभो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालकपालमाली च कमनीयः कलानिधिः त्रिलोचनो जलक्षेत्र श्रीशेषगोहरः त्रिनेत्रयोनिम्ब शान्तशान्तजनप्रियः पटुको बहुवेशश्च कटवाङ्गवरधारकः भूतादिकसर्वि भिक्षुकः परिचारकः ध्रुवो दिगम्बरशूरो हरिणः पाण्डुलोचनः प्रशान्तशान्तिदसिद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निरीशस्य ज्ञानचक्षुस्तपोमयः अष्टाधारशराधार सर्वयुक्तश्रीश्वरः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डीच नागयज्ञोपवीतिकः जन्मनो मोहनस्तम्भि मारणक्षोभणस्तदा शुद्धो नीराजलप्रज्ञो नित्यः मण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वागतारणो तनुव पुष्पभूतनिषेवितः कामी कलानिधिकान्त कामीव शतकृषि सहस्रशीलतोवेद प्रभुर्विष्णुर्जीविः अष्टोत्तरशतं नाम्नां